घोर संहारः सकललोकाय सर्वभूताय सत्य साक्षात्करा शंभो शंभो शंकरा ओम शिवोऽहम् ओम शिवोऽहम् रुद्रनामं भजेऽहं भजेऽहम् हर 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 महादेव ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च धूरे पदाय च नमो अन्त्रे सहनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च अंड ब्रह्मांड कोटि